योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् भाद्रपदमासे शुक्लपक्षे अष्टम्यां मन्दवासरे एतदनुसारं सेप्टेम्बर् मासस्य त्रयोविंशतितमे दिनाङ्के त्रयोविंशति उत्तरद्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकम् एतस्य सुमङ्गलग्रन्थस्य वयं श्रवणं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। सद्गुरुं नत्वा एव आत्मज्ञानं भवति इति कृत्वा अत्र स्वसद्गुरुं गोविन्दपादाचार्यं नत्वा अत्र आत्मविषयकं ज्ञानं यच्छन्ति भगवत्पादाः। आत्मनः कानिचित् विशेषणानि सन्ति। कीदृशोऽयम् आत्मा, किं वैशिष्ट्यं? सामान्यतः चत्वारि विशेषणानि सन्ति आत्मनः। कोऽयम् आत्मा इति प्रश्नः भवति, कः आत्मा इति प्रश्ने सति तत्त्वबोधाख्ये ग्रन्थे भगवत्पादैः एव उक्तं वर्तते यत् त्रिभिः शरीरैः भिन्नः वा त्रिभ्यः शरीरेभ्यः भिन्नः पञ्चकोशेभ्यः भिन्नः अवस्थात्रय साक्षी एवं च सच्चिदानन्दस्वरूपः इति चत्वारि विशेषणानि तत्र प्रदर्शितानि सन्ति। प्रायः अयं सिद्धान्तः न केवलं तत्त्वबोधाख्ये ग्रन्थे अपि तु यत्र यत्र आत्मनः चर्चा भवति तत्र तत्र एतस्य आत्मनः इमानि एव विशेषणानि स्युः, भवन्ति, भविष्यन्ति, स्थास्यन्ति। किन्तु अत्र विवेकचूडामणौ पुनरेकवारं भगवत्पादाः आत्मनः विविधानि विशिष्टानि अन्यानि अपि विशेषणानि प्रयच्छन्ति। तत्र अस्माभिः एकं विशेषणं ज्ञातम् अखण्डबोधम् अनन्तज्ञानं ज्ञानराशिः अनन्तज्ञानराशिः इति। द्वितीयम् एकं विशेषणम् अस्माभिः ज्ञातं सर्वप्रकाशम् सर्वान् प्रकाशयति सर्वं प्रकाशयति इति। सर्वप्रकाशम् सर्वान् प्रकाशयति, सर्वान्
एवं च सर्वं प्रकाशयति। अनेन एकेन आत्मना एव सर्वं प्रकाशितं वर्तते। अद्य अस्माभिः तृतीयस्य एकस्य विशिष्टस्य लक्षणस्य काचित् चर्चा कर्तव्या वर्तते। तद्लक्षणं श्लोके अस्ति। त्रयाणां श्लोकानां यः एकः गुच्छः अस्ति तस्मात् गुच्छात् एव भगवत्पादैः तत्र यानि विशेषणानि प्रदत्तानि सन्ति तेषु सदसद्विलक्षणम् इति एकं विशेषणं वर्तते आत्मनः। सदसद्विलक्षणं, सत् असत् इति अत्र द्वौ शब्दौ स्तः। सत् असत्, सत् नाम साकार स्वरूपः आत्मा, असत् नाम निराकार स्वरूपः आत्मा। न स्थूलः न सूक्ष्मः, न साकारः न निराकारः, एतादृशः सदसद्विलक्षणम्। अत्र विलक्षणम् एताभ्यां द्वाभ्यां भिन्नः, अर्थात स्थूल सूक्ष्माभ्यां भिन्नः एवं च साकार निराकाराभ्यां भिन्नः, एतादृशः अयम् आत्मा। तर्हि साकारात् अपि भिन्नः अस्ति, निराकारात् अपि भिन्नः वर्तते, अतीतः अस्ति, विलक्षणः अस्ति। स्थूलोऽपि नास्ति, सूक्ष्मोऽपि नास्ति। सूक्ष्मातिसूक्ष्मं यद् ज्ञानम् अस्ति तद् ज्ञानम् अस्ति यस्य। आत्मनः विषयः कः? ज्ञानप्राप्तिः। सामान्यतया इदमेकं लक्षणं न विस्मर्तव्यम्। तर्कसङ्ग्रहे आगच्छति ज्ञानाधिकरणम् आत्मा, तत्र आत्मनः इदं लक्षणं प्रदत्तं वर्तते यत् ज्ञानाधिकरणं, ज्ञानस्य यत् पात्रमस्ति, ज्ञानस्य यः आधारः अस्ति, ज्ञानस्य या स्थितिः अस्ति, सः आत्मा अस्ति इति तत्र उक्तं। ज्ञानाधिकरणम् आत्मा इति उक्तं तत्र। तर्हि अत्र पुनः कथयति भगवत्पादः, अयम् आत्मा स्थूलोऽपि नास्ति, अयम् आत्मा सूक्ष्मोऽपि नास्ति, किन्तु सूक्ष्मातिसूक्ष्मं यद् ज्ञानमस्ति तद् ज्ञानं प्राप्तुम् अयं विलक्षणः वर्तते। सूक्ष्मातिसूक्ष्मं ज्ञानम् अर्थात् तत्त्वज्ञानम्। तत्त्वशब्दस्य अर्थः कः भवति? तत्त्वम्। तर्हि तत्त्वशब्दस्य अर्थः भवति सूक्ष्मातिसूक्ष्मम् यदस्ति तत् तत्त्वमस्ति। विविधानि तत्त्वानि सन्ति। यथा स्थूलदृष्ट्या नेत्रे दृश्यते, कर्णौ अस्माभिः दृष्टौ, किन्तु नेत्रयोः द्रष्टुं या शक्तिः अस्ति सा सूक्ष्मातिसूक्ष्मा वर्तते, तत् तत्त्वमस्ति। कर्णौ दृष्टौ, किन्तु कर्णाभ्यां यत् श्रूयते सा श्रवणात्मिका या शक्तिः अस्ति सा शक्तिः सूक्ष्मातिसूक्ष्मा अस्ति, एवं च तत् तत्त्वमस्ति। एतस्य तत्त्वस्य अयं ज्ञाता अस्ति, अयं दृष्टा अस्ति, अयं साक्षी अस्ति, अर्थात अयम् आत्मा अस्ति। तर्हि स्थूल सूक्ष्माभ्याम् आकार निराकाराभ्याम् अयम् आत्मा, अयं ज्ञाता विलक्षणः अस्ति। अयम् आत्मा विलक्षणः अस्ति। स्थूल सूक्ष्माभ्यां भिन्नः, साकार निराकाराभ्यां भिन्नः इति कृत्वा सदसद् विलक्षणम् इति विशेषणम् आत्मनः भवति। अत्र द्वितीयैकवचनमस्ति। आत्मनः इदं वैशिष्ट्यं वर्तते। सूक्ष्मातिसूक्ष्मं ज्ञानम् अर्थात् तत्त्वज्ञानं यस्मिन् निहितमस्ति सः आत्मा वर्तते। स्थूल सूक्ष्माभ्यां भिन्नः, साकार निराकाराभ्यां भिन्नः वा एतैः सर्वैः यः विलक्षणः अस्ति। विलक्षणः नाम तादृशं वैशिष्ट्यं यादृशं वैशिष्ट्यम् अन्यत्र न दृश्यते तत्र एतस्य शब्दस्य प्रयोगः भवति विलक्षणम्। विलक्षणप्रतिभा अस्ति नाम एतादृशी प्रतिभा अस्माभिः कुत्रापि नावलोकिता इति कृत्वा इयं प्रतिभा विलक्षणप्रतिभा अस्ति। विशिष्टातिविशिष्टा प्रतिभा अर्थात् विलक्षणप्रतिभा। विशिष्टातिविशिष्टं ज्ञानं तर्हि तत् तत्त्वज्ञानं, तद् विलक्षणम् आत्मनः स्वभावः, आत्मनः वैशिष्ट्यम्। अर्थात् विलक्षण शब्दस्य यत्र प्रयोगः भवति तस्य अर्थः अस्ति यस्मै वा यदर्थम् अयं शब्दः प्रयुक्तः वर्तते तत्र सर्वातिरिक्तं वैशिष्ट्यं कुत्रचित् अस्ति।
चेदेव भवितुमर्हति, नान्यथा न। विलक्षण शब्दः बहु विलक्षण अस्ति, विलक्षणोऽयं शब्दः। तर्हि स्थूल सूक्ष्माभ्यां भिन्नः, साकार निराकाराभ्यां भिन्नः अयम् आत्मा वर्तते। तदनन्तरं पुनः एकं विशेषणं प्रदत्तमस्ति, नित्यम्। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। तर्हि तत्र नित्यः इति एकं विशेषणम् आत्मनः प्रयुक्तं वर्तते भगवता भगवद्गीतायां, किन्तु तत्र द्वितीय एकवचनं किं भवति? नित्यम्। नित्यः नित्यौ नित्याः प्रथमा नित्यम्। सदसद्विलक्षणः सदसद्विलक्षणौ सदसद्विलक्षणाः प्रथमा सदसद्विलक्षणम् द्वितीय एकवचनम्। अयम् आत्मा नित्यम् अर्थात् अपरिवर्तनशीलम्। कः नित्य पदार्थः? अपरिवर्तनशीलः पदार्थः नित्यः, अर्थात् यस्मिन् परिवर्तनं नागच्छति। एतस्मिन् शरीरे तु परिवर्तनं वर्तते, अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, नश्यति इति षट् प्रकारात्मकं परिवर्तनं शरीरे अस्ति, किन्तु आत्मनि परिवर्तनं नागच्छति। आत्मा अपरिवर्तनशीलः। बाल्यावस्थायां यः आत्मा यस्मिन् स्वरूपे आसीत् स एव आत्मा वर्तमान काले एतस्मिन् स्वरूपे अस्ति। अयमेव आत्मा वृद्धावस्थायां पुनः एतस्मिन् स्वरूपे एव भविता भविष्यति च। आत्मनि परिवर्तनं नास्ति। शरीरे परिवर्तनमस्ति, मनसि परिवर्तनमस्ति, बुद्ध्यां परिवर्तनमस्ति, एतेषु सर्वेषु तत्त्वेषु परिवर्तनं वर्तते, किन्तु आत्मनि परिवर्तनं कदापि नागच्छति। अतः उक्तं नित्यः अपरिवर्तनशीलः। यत्र किमपि परिवर्तनं नास्ति तादृशः नित्यः, अर्थात् देशकालाभ्यां परिच्छिन्नः नास्ति, अर्थात् अपरिच्छिन्नः। देशस्यापि प्रभावः आत्मनि न पतति, कालस्यापि प्रभावः आत्मनि न पतति। एतादृशः अत्र अपरिच्छिन्नः, देशकालवस्तु अपरिच्छिन्नः आत्मा, अर्थात् देशस्य नाम स्थानस्य। केचन जनाः तादृशाः भवन्ति, अस्माकं देशे ते भवन्ति चेत् कष्टं नास्ति, किन्तु कदाचित् परिभ्रमणाय विहारं कर्तुं ते विदेशं गच्छन्ति। तर्हि विदेशस्य वातावरणं, तस्य वातावरणस्य प्रभावः तस्य शरीरे पतति इति कृत्वा तत्र गत्वा पुनः तस्य स्वास्थ्यं स्थिरं न भवति। किं जातं? तस्य देशस्य, तस्य स्थानस्य शरीरे प्रभावः पतितः इति कृत्वा वातावरणानुगुणं शरीरे किमपि परिवर्तनम् आगतम्। तद्वत् कालस्यापि प्रभावः भवति। कालः नाम ऋतवः आगच्छन्ति, विविधाः ऋतवः आगच्छन्ति, तर्हि ऋतुप्रभावः मनुष्यस्य शरीरे पतति। तर्हि शरीरे प्रभावः पतति, आत्मनि प्रभावः न पतति। स्थानस्यापि प्रभावः आत्मनि नास्ति, एवं च कालस्यापि प्रभावः आत्मनि नास्ति। अतः देशकालाभ्यां भिन्नः, देशकालयोः अपि प्रभावः यस्मिन् नास्ति तादृशः अपरिच्छिन्नः, अर्थात् सदा सर्वदा एकस्याम् एव अवस्थायां स्थातुं शक्नोति तादृशोऽयमात्मा। अतः अत्र उक्तं नित्यम्। एतस्य अर्थः भवति, एकः अर्थः भवति अपरिवर्तनशीलः, द्वितीयः अर्थः भवति देशकालाभ्यां भिन्नः, अर्थात् देशकालयोः अपि प्रभावः यस्मिन् नास्ति तादृशः अयमात्मा इति कृत्वा नित्यः वा अत्र नित्यम्। तदनन्तरम् एकं विशेषणम् अत्र प्रदत्तमस्ति, सर्वगतम्। सर्वगतम्, सर्वेषु गतः, सर्वगतः। सर्वेषु नाम जीवेषु, ये शरीरधारिणः सन्ति तत्र सर्वत्र एतस्य उपस्थितिः वर्तते आत्मनः। अतः सर्वगतम् अर्थात् सर्वेषु अस्ति इति कृत्वा सर्वव्यापकः अस्ति। सर्वेषु व्याप्तः, सर्वव्यापकः, सर्वेषु अस्ति एतस्य उपस्थितिः इति कृत्वा सर्वगतम्, सर्वव्यापकः।
एवं च अत्र व्यापकता नाम सूक्ष्मेक्षितया सूक्ष्मेक्षिकया यस्य उपस्थितिः सर्वत्र प्रतीयते तादृशः अयं सर्वगतः। एतानि विशेषणानि विष्णोर् दिव्य सहस्रनाम स्तोत्रे अपि भगवतः सन्ति, किन्तु अत्र सूक्ष्मता अर्थात सर्वगतम्। सूक्ष्मेक्षिकया यदि अवलोक्यते चेत् न्यूनातिन्यूना स्वल्पातिस्वल्पा शरीरेण याः पिपीलिकाः सन्ति तासु पिपीलिकासु अपि अयम् आत्मा वर्तते, एवं च अस्मासु सर्वेषु अपि अयम् आत्मा तेनैव रूपेण वर्तते। शरीरस्य आकाराः भिन्नाः भिन्नाः सन्ति सर्वेषाम्। मनुष्येषु अपि सर्वेषाम् आकाराः भिन्नाः सन्ति, किन्तु मनुष्यं विहाय अन्यानि यानि शरीराणि सन्ति तेषु शरीरेषु अपि आकार भिन्नत्वं तु अस्ति एव, किन्तु आत्मनः भिन्नता नास्ति। आत्मनः भिन्नता नास्ति, तत्र तु आत्मा समानरूपेण सर्वत्र अस्ति इति कृत्वा सर्वगतं सर्वव्यापकत्वं सूक्ष्मत्वम् आत्मनः सूक्ष्मत्वं सर्वत्र अभिव्यक्तं भवति। अतः अत्र उक्तम् अयं सर्वव्यापकः आत्मा। आत्मना सर्वं व्याप्तम् अस्ति, आत्मानं व्याप्तं कर्तुं न कोऽपि समर्थः। अत्र सर्वगतम् इत्यस्य शब्दस्य बोधे इदमेकं वाक्यं महत्वपूर्णं वर्तते। तद्वाक्यं किम्? आत्मना सर्वं व्यक्तं भवति, आत्मा केनापि व्यक्तः न भवति। आत्मा केनापि व्यक्तः न भवति। अतः किमर्थम् आत्मा केनापि व्यक्तः न भवति? तर्हि अग्रिमं विशेषणं महत्वपूर्णं वर्तते, सुसूक्ष्मम्। यदि भवतां पार्श्वे ग्रन्थः अस्ति, तत्र श्लोकः अस्ति चेत् भवन्तः द्रष्टुं प्रभवन्ति यदत्र एतस्य विशेषणस्य उपयोगः, तदनन्तरम् एतस्य आत्मनः यद् विशेषणम् अत्र प्रयुक्तं, तर्हि सर्वेषामपि विशेषणानाम् एका शृङ्खला वर्तते इति कृत्वा तत्र दर्शितोऽयं प्रसङ्गः, प्रदर्शितोऽयं श्लोकः, एवं च प्रदर्शितानि तानि विशेषणानि सन्ति। तर्हि अत्र अग्रिमं विशेषणं वर्तते सुसूक्ष्मम्। सूक्ष्मेक्षिकया अवलोक्यते चेत् तत्र एका चर्चा आगता, सदसद् विलक्षणम् इत्यत्र। सूक्ष्मातिसूक्ष्मम् इति सुसूक्ष्मम्, तत्र सु उपसर्गः अस्ति। सूक्ष्मम् अर्थात् स्थूललोचनाभ्यां द्रष्टुं न शक्यते तादृशं सूक्ष्मम्। वातावरणेऽपि बहवः जीवाः अत्र परिभ्रमन्ति, उड्डयन्ति, जीवन्ति, किन्तु सूक्ष्मदृष्टिः नास्ति इति कृत्वा वयं द्रष्टुं न प्रभवामः। स्थूललोचनाभ्यां यदवलोकयितुं शक्यते तदेव वयम् अवलोकयामः, किन्तु अन्येऽपि तादृशाः सूक्ष्माः जीवाः सन्ति। तर्हि तेषां सूक्ष्माणां जीवानां दर्शनं न भवति, अवलोकनं न भवति। तर्हि एतस्य सूक्ष्मातिसूक्ष्मभूतस्य आत्मनः कदा कया रीत्या दर्शनं कर्तुं शक्यते? किन्तु अत्र भगवत्पादैः उक्तं, भवतु स्थूललोचनाभ्यां स्थूलातिस्थूलजीवाः न दृश्यन्ते, अपि तु आत्मानं द्रष्टुं शक्यते। आत्मानं द्रष्टुं शक्यते ज्ञानेन, साधनया, ध्यानेन, उपासनया, अंतःकरण शुद्धेन एतस्य आत्मनः दर्शनं कर्तुं शक्यते। किन्तु अयं सुसूक्ष्मं सर्वव्यापकः अस्ति, अत्र सूक्ष्मता अस्ति इति कृत्वा परिमाणं कर्तुं न शक्यते। आत्मनः परिमाणं कर्तुं न शक्यते। यस्य जीवस्य परिमाणं कृतं वर्तते, श्वेताश्वेतरोपनिषदि उक्तमस्ति, बालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवस्य विज्ञेयः स चानन्त्याय कल्पते इति श्वेताश्वेतरोपनिषदि जीवः कियान् वर्तते, कीदृशः अस्ति, तस्य स्वरूपं किं, तस्य मापनं किं, तस्य परिमाणं किं, तर्हि तत्र जीवविषये उक्तमस्ति। किन्तु आत्मनः विषये तथा उक्तं नास्ति। यदात्मा एतादृशः अस्ति, स्वल्पः अस्ति, आकारः एतादृशः अस्ति, एवं प्रकारेण तस्य परिमाणं वर्तते इति आत्मनः विषये न उक्तं, जीवविषये उक्तमस्ति। आत्मनः विषये यदि उक्तमस्ति चेत् अहं न जानामि।
किन्तु यत्र यत्र आत्मनः वर्णनम् आगच्छति तत्र सूक्ष्मातिसूक्ष्मः सर्वगतः सदसद्विलक्षणः सर्वप्रकाशकः अजः शाश्वतः पुराणः न हन्यते एतानि सर्वाण्यपि विशेषणानि आगच्छति। विशुद्धः प्रबुद्धः निर्विकारः एतानि सर्वाण्यपि विशेषणानि सन्ति। किन्तु आत्मनः परिमाणं किम्? आत्मनः स्वरूपं दर्शितमस्ति किन्तु परिमाणं न दर्शितं, मापितुं न शक्यते। किन्तु जीव विषये तु उक्तं वर्तते यत् बालाग्रशतभागस्य एकः केशः स्वीकृतः तस्य केशस्य शतभागाः कर्तव्याः, शतभागस्य शतधा कल्पितस्य च पुनः तेषु शतभागेषु एकः भागः स्वीकर्तव्यः, तस्य पुनः शतभागाः शतं भागाः कर्तव्याः। भागः जीवस्य विज्ञेयः। जीवः तावान् वर्तते। एकः केशः स्वीकृतः तस्य केशस्य यः अग्रिमभागः अस्ति तस्य अग्रिमभागस्य शतविभागाः कर्तव्याः, तेषु शतविभागेषु एकः भागः स्वीकर्तव्यः, पुनः तस्य शतविभागाः कर्तव्याः। पश्चात् यः एकः भागः अस्ति तावान् जीवः अस्ति, जीवस्य तत् स्वरूपम् अस्ति। विचारयन्तु ऋषीणां चिन्तनं कीदृशमस्ति। एतस्मिन् विषये गूगलं किं कथयति एवं च वैज्ञानिकाः किं कथयन्ति इति अस्माभिः ज्ञेयं भवति। यदि भवन्तः, अहं तु प्रायः प्रयोगं न करोमि, किन्तु यदि भवन्तः इच्छन्ति चेत् गूगलं पृच्छन्तु यत् जीवस्य परिमाणं किम्, वाट् इस् द सैज् आफ् जीवा, किं वदति तत् पश्चात् ज्ञेयं, किन्तु कदाचित् तत्र उत्तरं न स्यात् इति अहम् आकलयामि। अत्र अस्माकं ऋषीणाम् इदं चिन्तनं वर्तते यत् जीवस्य परिमाणं निश्चितं वर्तते, यद् एतावान् जीवः अस्ति, एतादृशः जीवः अस्ति। आत्मा विषये पुनः अद्यावधि विशेषणानि बहूनि पठितानि, स्वरूपं बहुधा ज्ञातं। तत्त्वबोधे आत्मबोधे श्रीमद्भागवत महापुराणे द्वितीय स्कंदे चतुर्थ स्कंदे एकादश स्कंदे बहुवारम् आत्मनः स्वरूप विषय आगच्छति। उपनिषत्सु आत्मनः स्वरूपमेव अस्ति, उपनिषत्सु अन्यः कश्चित् विषयः नास्ति। तत्र शुद्धात्म विषये एव निरूपणं विहितमस्ति, किन्तु कदाचित् कुत्रचित् अस्माभिः समग्रं संस्कृतवाङ्मयं न पठितम् इति कृत्वा एतद् वक्तुम् अस्माकम् अधिकारः नास्ति, अस्माकं नाम मम अधिकारः नास्ति। किन्तु आत्मनः परिमाण विषये कदाचित् कुत्रचित् किमपि न स्यात्। परिमाण विषये यद् एतावान् अस्ति, यथा जीव विषये उक्तं तथा आत्मनः विषये न स्यात्। किन्तु आत्मनः विशेषणानि बहूनि सन्ति। तेषु विशेषणेषु इदम् एकं विशेषणं वर्तते सुसूक्ष्मम्। सर्वेषु अयं व्याप्तः अस्ति, सर्वेषु जीवेषु अयम् आत्मा अस्ति। पुनः सर्वेषु जीवेषु यः आत्मा अस्ति तस्य आत्मनः स्थितिः स्वरूपं वैशिष्ट्यं सर्वं समानम् अस्ति इति कृत्वा पूर्वम् अस्माभिः उक्तं यत् शरीर विषये सर्वेषां भिन्नता अस्ति, किन्तु आत्मनः विषये सर्वेषां भिन्नता नास्ति। हनुमान् स्वयं कथयति भगवन्तं रामचन्द्रं वा भगवते रामचन्द्राय देहबुद्ध्या दासोऽस्मि, जीवबुद्ध्या त्वदंशकः, आत्मबुद्ध्या त्वमेवाहम्। यदि आत्मनः परिचयः देयः भवति चेत् यः आत्मा मयि अस्ति स एव आत्मा त्वयि अस्ति। आत्मदृष्ट्या आवां समानौ, किन्तु जीवदृष्ट्या यदि परिचयः दीयते चेत् अहं दासः, भवान् स्वामी, अहं सेवकः। देहदृष्ट्या यदि परिचयः देयः भवति चेत् अहं सेवकः, भवान् स्वामी। जीवदृष्ट्या यदि परिचयः देयः भवति चेत् भवान् अंशी, अहम् अंशः, भवतामेव अंशः, किन्तु आत्मबुद्ध्या त्वमेवाहम् इत्यत्र स्पष्टं भवति यत् आत्मनः परिचयः, आत्मिकः परिचयः सर्वेषां समानः वर्तते। यथा रामचन्द्रे आत्मा अस्ति तद्वदेव हनुमति आत्मा अस्ति। तर्हि सुसूक्ष्मम्, अत्र सर्वव्यापकत्वं सूक्ष्मातिसूक्ष्मं परिमाणं कर्तुं न शक्यते, मापनं कर्तुं न शक्यते एतादृशः आत्मा। तदनन्तरम् एकं पुनः विशेषणं प्रदत्तमस्ति, अन्तर्बहिःशून्यम्। अन्तर्बहिःशून्यम् आत्मनः विभाजनं कर्तुं न शक्यते। यद् बहिर्भागे भवति चेत् एतादृशः भवति, अन्तः भागे भवति चेत् एतादृशः भवति। अन्तर्बहिःशून्यम्
सर्वत्र तस्य समाना स्थितिः एव वर्तते। कस्यचित् मनुष्यस्य यदा मरणं भवति, मृत्युः भवति, तस्मिन् समये किं भवति? शरीरात् आत्मा निर्गच्छति। तर्हि निर्गच्छति तदानीं सः बहिः अस्ति। यदा जीवति तदानीम् आत्मा अन्तः अस्ति। कदाचित् कश्चित् साधकः अस्ति, साधनायामपि तेन प्रकारेण उपविशति वा कश्चित् योगारूढः अस्ति चेत् साधनावसरे अपि आत्मानं बहिः निष्कासयितुं शक्नोति। इयमपि एका विद्या वर्तते, सत्यम्। आगच्छति श्रीमद्भागवत महापुराणे 11 स्कन्धे। किन्तु यदा साधनया सः आत्मा बहिः आगतः तस्मिन् समये आत्मनः यत् स्वरूपम् अस्ति, आभ्यन्तर जगति यदा आत्मा भवति तस्मिन् समये आत्मनः यत् स्वरूपम् अस्ति तत् समानम् अस्ति। अतः अन्तर्बहिः शून्यं, तत्र शून्यत्वम् अस्ति। बहिः अपि यादृशः अस्ति, अन्तः अपि तादृशः एव वर्तते। अयं सत्यः, सर्वव्यापी, एकः, अद्वितीयः। एवञ्च उभयत्र यस्य समाना स्थितिः वर्तते। उभयत्र नाम अन्तः बहिः समाना स्थितिः। एतादृशः अयमात्मा वर्तते। तर्हि सर्वेषु देशेषु, सर्वेषु कालेषु अयं समानरूपेण एव वर्तते। कश्चित् जनः परिभ्रमणार्थं गच्छति, विदेशं गच्छति चेत् भारतदेशे अस्ति, तस्मिन् समये आत्मनः यत् स्वरूपम् अस्ति तादृशमेव स्वरूपं पुनः अन्यत्र विहारं कर्तुं गच्छति चेत् तत्रापि तथैव अस्ति। कालानुगुणं यदि अवलोक्यते, कालः नाम समयः, समयानुगुणम् अवलोक्यते चेत् पुनः सः समानः। बाल्यावस्थायाः यः कालः आसीत् तस्मिन् काले आत्मनः यत् स्वरूपम् आसीत्, पुनः युवावस्थायामपि आत्मनः तदेव स्वरूपम् अस्ति। तस्मिन् स्वरूपे भिन्नता नास्ति, परिवर्तनं नास्ति। अयम् अपरिवर्तनशीलः इति अस्माभिः अग्रे ज्ञातम्। एतेषु सर्वेषु विशेषणेषु यदि कस्यचित् एकस्य विशेषणस्य पूर्णबोधः भवति चेदपि पर्याप्तं वर्तते, चेदपि पर्याप्तम् अस्ति। तर्हि अत्र उक्तम् अन्तर्बहिः शून्यम्। देशकालयोः अपि प्रभावः नास्ति, देशकालयोः अपि प्रभावः नास्ति। अत्र देशकालयोः प्रभावः नास्ति षष्ठी द्विवचनं, देशकालयोः अपि प्रभावः नास्ति इति सप्तमी द्विवचनं। देशे च काले च प्रभावः नास्ति, देशस्य कालस्य च प्रभावः नास्ति। अयम् आत्मा वर्तते। अतः अन्तर्बहिः शून्यम् इति एकम् उक्तम्। अग्रे च एकं विशेषणं प्रदत्तं वर्तते, अनन्यमात्मनः। अनन्यमात्मनः इति एकं विशेषणम् अत्र प्रयुक्तं वर्तते। अर्थात् यः आत्मा भवत्सु अस्ति स एव आत्मा मयि वर्तते, तस्मात् भिन्नः नास्ति इति अनन्यमात्मनः। कश्चित् अन्यः नास्ति, स एव वर्तते, स एव आत्मा अस्ति। तर्हि विचारयन्तु एतस्य सर्वव्यापकत्वं कीदृशं वर्तते। यः आत्मा भवत्सु अस्ति स एव आत्मा मयि वर्तते। आत्मिकदृष्ट्या तत्र न कश्चित् भेदः, न किमपि वैलक्षण्यं। यद् भवतु एतस्मिन्नपि आत्मा अस्ति, किन्तु स आत्मा एतादृश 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 अस्ति। एतस्मिन्नपि आत्मा अस्ति, किन्तु अयम् आत्मा एतादृश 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 अस्ति। तर्हि अत्र आत्मनः विशेषणानि भिन्नानि, एतस्य शरीरे यः आत्मा अस्ति तस्य आत्मनः विशेषणानि भिन्नानि इति न। सर्वत्र आत्मनः विशेषणानि समानानि सन्ति। भवतु सः आत्मा कस्यचित् मशकस्य अस्ति, कस्यचित् कुक्कुरस्य अस्ति, कस्यचित् गजस्य अस्ति, कस्यचित् अश्वस्य अस्ति, कस्यचित् मनुष्यस्य अस्ति, किन्तु आत्मनः यानि विशेषणानि सन्ति तानि विशेषणानि तु सर्वेषामपि समानानि एव सन्ति। अतः अयम् एकः एव आत्मा। तर्हि यथा एकः परमात्मा अस्ति तद्वद् एकः एव आत्मा अस्ति, किन्तु स आत्मा प्रतिशरीरं भिन्नः। प्रतिशरीरं भिन्नः नाम तत्र भिन्नता नास्ति, किन्तु आत्मा समानरूपेण प्रतिशरीरं भिन्नः। सर्वेषु शरीरेषु अस्ति इति कृत्वा भिन्नः, किन्तु तात्विकदृष्ट्या तु एकः एव। एतादृशः अयमात्मा।
यह आत्मा तात्विक दृष्ट्या सर्वत्र समान रूपेणैव अस्ति, एकः एव अस्ति, किन्तु शरीर भिन्नमस्ति इति कृत्वा आत्मापि भिन्नः प्रतीयते, किन्तु नास्ति। शरीरं भिन्नं किन्तु प्रतिशरीरम् आत्मा अस्ति, सः आत्मा समानः, किन्तु सर्वेषु शरीरेषु अस्ति। विचारयन्तु, शरीराणि विविधानि सन्ति, पृथक् पृथक् सन्ति, किन्तु आत्मा एकः एव अस्ति। कया रीत्या एतद् भवितुम् अर्हति इति न जानामि। कीदृशी परमात्मनः रचना अस्ति इति आकलयितुं न शक्यते, विचारयितुं न शक्यते, कल्पनातीतम् इदं सर्वं वर्तते। शरीरं भिन्नं किन्तु तस्मिन् शरीरे स्थापितः आत्मा सर्वेषां समानः। कया रीत्या इदं भवितुम् अर्हति? अयं विषयः अस्माभिः कदाचिदपि बहु दीर्घदृष्ट्या न विचारितः। तात्विकदृष्ट्या अत्र विचारः कर्तव्यः। यत् कीदृशी रचना परमात्मना कृता वर्तते, यदत्र शरीराणि सर्वेषां भिन्नानि सन्ति, किन्तु तेषु शरीरेषु स्थितः आत्मा सर्वेषां समानः वर्तते। शुद्धः अस्ति, बुद्धः अस्ति, कैवल्यः अस्ति, निरञ्जनः अस्ति, निराकारः अस्ति, बहूनि विशेषणानि सन्ति, किन्तु एकं महापुरुषं दृष्ट्वा आत्मनः यानि विशेषणानि अस्माभिः उच्यन्ते, सामान्यपुरुषं दृष्ट्वा यदि आत्मनः एव विशेषणानि वक्तव्यानि सन्ति चेत् तानि एव विशेषणानि पुनः अत्र सङ्गच्छन्ते, समानरूपेण तत्र भवति। तद् वयं न विचारयामः। अयं महापुरुषः अस्ति, अयं सामान्यपुरुषः अस्ति। शारीरिकदृष्ट्या, व्यावहारिकदृष्ट्या, अध्यात्मदृष्ट्या कदाचित् अयं भेदः अस्ति, यदयं महापुरुषः, अयं सामान्यपुरुषः। किन्तु यदा आत्मनः केन्द्रस्थाने परिचयः देयः भवति, आत्मा केन्द्रीकृत्य यदि परिचयः देयः भवति चेत् उभावपि समानौ। सामान्यपुरुषे यः आत्मा अस्ति स एव आत्मा प्रबुद्धपुरुषे अपि अस्ति, समानः अस्ति। आत्मनः स्थितिः समाना, आत्मनः परिचयः समानः, आत्मनः वैशिष्ट्यं समानम्, आत्मनः विलक्षणता समाना वर्तते। भवतु एतस्मिन्नपि आत्मा अस्ति, स आत्मा विलक्षणः, किन्तु एतस्मिन्नपि आत्मा अस्ति, स आत्मा विलक्षणः, किन्तु तद् वैलक्षण्यं द्वयोः अपि समानमेव अस्ति। शारीरिक दृष्ट्या, व्यावहारिक दृष्ट्या, कौटुंबिक दृष्ट्या, पारिवारिक दृष्ट्या, अध्यात्म दृष्ट्या कदाचित् भेदः अस्ति, किन्तु आत्मनः केन्द्रस्थाने यदि परिचयः देयः भवति चेत् तत्र भिन्नता नास्ति, पार्थक्यं नास्ति, पृथक्ता नास्ति, भेदः नास्ति, समानत्वम् अस्ति। इति कृत्वा अत्र उक्तम् अनन्यमात्मनः, न अन्यः, एकः एव। परमात्मनः समीपे एकः एव आत्मा अस्ति, स एव आत्मा तेन सर्वेषु शरीरेषु स्थापितः। परमात्मनः सविधे शरीराणि बहूनि आसन्, तत्र प्रतिलिपि नास्ति। शरीराणि भिन्नानि भिन्नानि सन्ति, प्रतिशरीरं भवतु मनुष्यः नाम एकः एव मनुष्यः वा एकमेव मनुष्यस्य शरीरमिति न, यावन्तः मनुष्याः सन्ति तेषु सर्वेषु मनुष्येषु शारीरिकदृष्ट्या भिन्नता अवलोक्यते। इति कृत्वा अस्माभिः एतस्य हस्तस्य चिह्नं कुत्रचित् दीयते चेत् सर्वेषां चिह्नं भिन्नमस्ति, समानं नास्ति। नान्यथा अङ्गुष्ठः समानः प्रतीयते, किन्तु अङ्गुष्ठस्य यत् चिह्नमस्ति तद् भिन्नमस्ति। तथापि शारीरिकदृष्ट्या कदाचित् समानता दृश्यते। मम अत्र नासिका अस्ति चेत् भवतां सर्वेषामपि अत्रैव नासिका अस्ति, कस्यचित् अत्र बालप्रदेशे नासिका अस्ति तथा नास्ति, अत्र कर्णौ स्तः चेत् भवतां सर्वेषाम्। अतः शारीरिकदृष्ट्या वयं सर्वेपि समानाः। शारीरिकदृष्ट्या द्रष्टुं समानाः, तत्रापि समानत्वं तु नास्ति एव। समानत्वं प्रतीयते, किन्तु वयं न समानाः शारीरिकदृष्ट्या। तथापि यत्र यत्र शरीरे यद् यत् चिह्नमस्ति, यद् यत् स्थानमस्ति, यस्मिन् भागे यद् अङ्गमस्ति, तेन अङ्गेन वयं समानाः, किन्तु तथापि तत्र पार्थक्यमस्ति, पृथक्त्वमस्ति। तत् पृथक्त्वम् इदानीं वयं नावलोकयामः, कारणं शरीरस्य इयं चर्चा नास्ति, आत्मनः अस्ति, किन्तु आत्मा तु प्रतिशरीरं समानः एव वर्तते इति अत्र भगवत्पादाः अनन्यमात्मनः इति विशेषणेन इदं स्पष्टं कुर्वन्ति यत् यः आत्मा मयि वर्तते तस्मात् एव कश्चित् भिन्नः आत्मा भवत्सु अस्ति इति न, सर्वेषु समानरूपेण एकः एव आत्मा स्थितः वर्तते। समोहं सर्वभूतेषु इति भगवता उक्तं वर्तते भगवद्गीतायाम्। समोहं सर्वभूतेषु, सर्वभूतेषु अहं समः, समः नाम समानरूपेण व्याप्तः अस्मि इति उक्तं वर्तते। अस्तु,
कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्यां धन्यवादपुरस्सरम् अस्माभिः सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ